नमः सर्वेभ्यः। अद्य दशगणी प्रक्रियायां चतुर्दशः पाठः। अद्य वयं विधिलिङ्लकारस्य प्रत्ययनिर्माणं पश्यामः। तथैव तत्र अङ्गकार्यम्, अङ्गस्य प्रत्ययस्य योजनं कथं भवति इत्यपि पश्यामः। गतवर्गे एनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतवर्गे विधिलिङ्लकारे प्रत्ययनिर्माणार्थम् उपयुज्यमानानां सूत्राणाम् अर्थं ज्ञातवन्तः। पुनरेकवारं पश्यामः। तत्र लिङ्गसीयुट् इत्यारभ्यते। लिङ्लकारस्य सीयुट् आगमः भवति। लिङ्लकारस्य स्थाने ये तिप् प्रत्ययाः, तिङ् प्रत्ययाः, तेषां सर्वेषामपि सामान्यतः सीयुट् इति आगमः विधीयते। अग्रिमसूत्रेण यासुट् परस्मैपदेषु उदात्तः ङिच्च इत्युक्त्वा परस्मैपदप्रत्ययानां यासुट् आगमः भवति इत्युच्यते। एवञ्च परस्मैपदेषु यासुट् इति आगमः, आत्मनेपदेषु सीयुट् इति आगमः भवति इति व्यवस्था। किदाशिषि इति सूत्रेण यः यासुडागमः विहितः तस्य कित्वं विधीयते। पूर्वत्र ङित्वम् आसीत्, आशीर्लिङ्लकारे यदि सः यासुडागमः भवति तर्हि तस्य कित्वं भवति। ङित् कित् एतयोः कदाचित् कार्ये भेदः भवति, तदर्थम् एवम् उच्यते। यासुट् सीयुट् इति आगमद्वयम् उभयोः अन्यतरः आगमः भवत्येव, सर्वेषां प्रत्ययानां भवति। ततः आदेशाः उच्यन्ते। झस्य रन्, आत्मनेपदे प्रथमपुरुष बहुवचनप्रत्ययः त आतां झ, तस्य स्थाने रन् इति आदेशः भवति। इटः अत्, इट् इति आत्मनेपदे उत्तमपुरुषे एकवचनप्रत्ययः, इड् वहि महिङ्, तस्य अत् अकारः आदेशः भवति। झेः जुस्, परस्मैपदे प्रथमपुरुष बहुवचने यः झि प्रत्ययः तस्य जुस् इति आदेशः। एते त्रयः आदेशाः। सुट् तिथोः इत्यनेन तकार थकारयोः, यत्र कुत्रापि प्रत्यये तकारः थकारो वा अस्ति चेत् तस्य सुट् इति आगमः अपि विधीयते। एवञ्च विधिलिङ्लकारे त्रयः आदेशाः विशिष्य विधिलिङ्लकारस्य, झस्य रन्, झेः जुस्, इटः अत्। एवम् आगमाः अपि त्रयः, सर्वेषां परस्मैपदप्रत्ययानां यासुट् इति आगमः। तत्र तकारस्य उकारस्य च लोपे यास् इति आगमः। सर्वेषाम् आत्मनेपदानां सीयुट् इति आगमः। तत्र पुनः सीय् इति वस्तुतः आगमः। उभयोः पदयोः यत्र प्रत्यये तकारः थकारो वा अस्ति तत्र सुट् इति आगमः। एतदतिरिच्य लङ्लकारे ये प्रत्ययादेशाः इत्युक्ते ङित् लकाराणां ये आदेशाः विहिताः। नित्यं ङितः इति वस्मसोः सकारलोपः, इतश्च इति इकारस्य लोपः, तस्थस्थमिपां तां तं तामः इति आदेशः। एतत्तु अत्रापि भवति। एषः लिङ्लकारः, विधिलिङ् वा आशीर्लिङ् वा, सोऽपि ङित् अस्ति इत्यतः तेऽपि आदेशाः अत्र भवन्ति। तर्हि प्रत्ययनिर्माणं कथं क्रियते विधिलिङ्लकारे इति पश्यामः। एतदवगन्तव्यं, विधिलिङ्लकारे अत्रैव अवधानम् अपेक्ष्यते प्रत्ययनिर्माणे, यतोहि तत्र बहुधा सूत्राणां प्रवृत्तिः भवति। प्रत्ययेषु निर्मितेषु अङ्गस्य योजनं बहु सरलं। किमर्थम् इत्यपि अग्रे पश्यामः। आदौ प्रत्ययनिर्माणं कथं भवति। So the first step
in deriving the pratyayas for Vidhiling. So we start with the usual ti, tas, jhi, si, thas, tha, mi, vas, mas, ta, atam, jha, tha, satham, dhvam, id, vahi, mahing. Tatra prathama सोपाने लङ्लकारस्य प्रत्ययाः यथा भवन्ति तथा तानि कार्याणि अपि च लिङ्लकारस्य विशिष्टाः आदेशाः त्रयः आदेशाः ये दृष्टाः. सो तस्थस्थमिपां तां तं त अम् दृश्यते किल. सो किमस्ति तां तं त अम् नित्यं इतः इति व म सकारलोपः इतश्च इति त स तत्रापि इकारस्य लोपः. एतत्तु लङ्लकार प्रत्ययाः. आत्मनेपदे लङ्लकारस्य किमपि कार्यं नास्ति. तेन सह अत्र त्रिषु स्थलेषु लिङ्लकारस्य विशिष्टः आदेशः झेः जुस् झस्य रन् इटः अत् एते प्रत्यय आदेशाः. So these are all the adeshas which happen in Vidhiling. So whatever happens in Lang, we are still doing. Along with that, three karyas specific for Ling. So jhe jus, itaha at, jhasya ran. Right? So t, tam, uhu, s, tam, ta, am, va, ma iti parasmaipade. Ta, atam, ran, thaha, atham, dhvam, a, vahi, mahi iti atmanepade bhavati. Okay. So first is the adesha. Pratyayasya yah adeshah sah adeshah kartavyah. So ti asti itascha iti ikarasya lope t. Tas tasthastamipam tam tam tamah tam. Jhi jherjus us. Rutvam visargah sarvada ante bhavati. Atah us ityapi svikartum shakyate. Si itascha, so s. तस्थस्थमिपां तां तं त अम् त्रिषु अपि आदेशः. वस् नित्यं यतः व मस् म. आत्मनेपदे टितात्मनेपदानां टेरे इति न भवति. टित् लकारः न. सो त आतां किमपि नास्ति. झ इत्यस्य स्थाने रन्. थास् आथां ध्वं वहि महि किमपि परिवर्तनं नास्ति. इट् इ इत्यस्य स्थाने अ इति भवति. स्पष्टम्. इदानीं द्वितीय सोपानं किम्. आदौ प्रत्ययस्य आदेशः क्रियते. द्वितीय सोपाने आगमः क्रियते. यथा जानीमः उभयोः पदयोः आगमः विहितः अस्ति. यासुट् सीयुट्. परस्मैपदेषु यासुट् भवति. आत्मनेपदेषु सीयुट् भवति. सर्वेषां प्रत्ययानाम् आद्यवयवः. टित्वात् आद्यन्तौ टकितौ इति आद्यवयवः. So you just add yas everywhere. So yas t, yas tam, yas uhu. किमपि चिन्तनीयं नास्ति. सर्वेषां प्रत्ययानां भवति. एवमेव आत्मनेपदप्रत्ययः चेत् सीय त, सीय आतां, सीय रन्. सर्वत्र सीय इति आगमः भवति. So आदौ आदेशः क्रियते प्रत्ययस्य. तदनन्तरं यः आगमः पदम् आश्रित्य भवति आगमः. परस्मैपदानां यास् आगमः. आत्मनेपदानां सीय् आगमः. तृतीयमस्ति सुट् आगमः. एषः आगमः सर्वत्र न भवति. कुत्र भवति? तकार थकारयोः. यत्र तकारः त अस्ति चेत् तकारस्य आदौ सकारः. सकारस्य आदौ क्षम्यतां तकारस्य आदौ सकारः भवति. So yas s t. So the red is the yasut agama, green is the sut agama. We have to add it to the beginning of the takara. So tam takarah asti tatsya adyavayavah s. Tam ta. Ta. Here atam iti pratyayah. तत्र तकारात् पूर्वं सकारः भवति. आस्ताम्. सुडागमः प्रत्ययस्य आदौ न भवति. तकारस्य आदौ भवति अथवा थकारस्य आदौ भवति. सो अत्र न ज्ञायते भेदः. यतोहि तकारः प्रत्ययस्य आदौ अस्ति. किन्तु आतां तकारः प्रत्ययस्य मध्ये अस्ति चेत् तकारात् पूर्वं सकारः.
सो सीय आस ताम, सीय स थाः थकारस्य, आस्थाम् अत्रापि थकारस्य। एवं तृतीयस्तरे प्रत्यये तकारः थकारो वा अस्ति चेत् तस्य सुट् आगमः कर्तव्यः। ओके, सो फर्स्ट प्रत्ययस्य आदेशः, सेकेंड यासुट् अथवा सीयुट् आगमः, तृतीयं सुट् आगमः। ओके, अत्र कश्चित् प्रश्नः अस्ति। इटः स्थाने अट्, वस्तुतः सः अट् न अत्, अत् इति तत्र तपरकरणं ह्रस्वः अकारः इति बोधयितुं वस्तुतः तत्र स्पष्टप्रतिपत्त्यर्थम्। If he just gives the adesha as itaha plus a, he will have to do ito a अनन्तरं येङ्गः पदान्तादति इत्यनेन पूर्वरूपे इटो इत्येव रूपं भवति. The sutra would have been ito if it is just in, he had said itaha a. तत्र स्पष्टप्रतिपत्त्यर्थं तकारः योजितः इटः अत् इत्यनेन। अतः तत्र सः तपरकरणस्य तकारः वस्तुतः इत् संज्ञा न तस्य तकारस्य। सो अकारः अत् इत्यनेन ह्रस्व अकारः इटः आदेशः भवति। रन् इत्यत्र नकारस्य लोपः किमर्थम्, इत्संज्ञा लोपः किमर्थं न भवति इत्युक्ते न विभक्तौ तुस्माः, विभक्तौ विभक्तिप्रत्ययेषु तवर्गवर्णानाम् इत्संज्ञा न भवति इत्यस्ति। अतः अत्र रन् इत्यत्र नकारस्य लोपः न भवति। अन्ये केऽपि प्रश्नाः? एतावत् पर्यन्तं ज्ञातं प्रत्ययस्य आदेशः यासुट् अथवा सीयुडागमः, सुडागमः। इदानीम् अग्रे सकारस्य लोपः भवति विधिलिङ् लकारे। तत्र सूत्रमस्ति लिङः सलोपः अनन्त्यस्य। लिङ् लकारे अनन्त्यस्य सकारस्य लोपः भवति। तत्रापि कीदृशलिङ् लकारे? सार्वधातुकलिङ्गः। तत्र सार्वधातुके इति अनुवर्तते। सो सार्वधातुकसंज्ञा यस्य अस्ति तादृशस्य लिङ् लकारस्य अनन्त्यस्य सकारस्य लोपः। लिङ् लकारे अनन्त्यः सकारः अस्ति चेत् तस्य लोपः भवति इत्युच्यते। तत्र लिङ् लकारः सार्वधातुकः, लिङाशिषि इति सूत्रेण आशीर्लिङ् लकारस्य आर्धधातुकसंज्ञा अस्ति। सो तिङ् षित् सार्वधातुकम्, आर्धधातुकं शेषः, लिट् च लिङाशिषि इति सूत्रक्रमः। चतुर्भ्यां सूत्राभ्यां सार्वधातुकम् आर्धधातुकम् इति संज्ञाद्वयं विधीयते। सामान्यतः सर्वे तिङ् प्रत्ययाः सार्वधातुकाः सर्वेषु लकारेषु, किन्तु लिट् लकारस्य इव आर्धधातुकसंज्ञा विधीयते। एवमेव लिङ् आशिषि आशीर्लिङ् लकारः आर्धधातुकः विशिष्य विहितत्वात्। अयमेव भेदः, विधिलिङ् लकारः सार्वधातुकः, आशीर्लिङ् लकारः आर्धधातुकः। इदानीं पाणिनिना यदा कार्याणि दीयन्ते सामान्यतः लिङ् लकारस्य सामान्यतः कार्याणि दत्तानि। कुत्र भेदः कल्प्यते? अत्र सार्वधातुकलिङ्गः किञ्चित् भिन्नं कार्यं भवति, आर्धधातुकलिङ्गः किञ्चित् भिन्नं कार्यं भवति। तेनैव क्रमेण पाणिनिना तयोः लकारयोः रूपभेदः साध्यते। एवम् इदानीम् अत्र सार्वधातुकाधिकारे किमुच्यते? लिङ्गः सार्वधातुकलिङ्गः अर्थात् विधिलिङ् लकारस्य अनन्त्यस्य सकारस्य लोपः। सो यासुट् इत्यत्र यः सकारः, सीयुट् इत्यत्र यः सकारः, सुट् इत्यत्र यः सकारः, त्रयाणामपि आगमानां सकारस्य लोपः अनेन सूत्रेण क्रियते। The sakara which is a part of all three. In sut it is only sakara, but in yas there is something else, but the sakara is deleted by lingas salopo anantyasya. वस्तुतः प्रक्रियालेखनसमये वयं द्विवारं लिखामः। यदि सकारद्वयम् अस्ति, यासुटः सुटः उभयोः सकारः अस्ति, तर्हि द्विवारं लिङस्सलोपो अनन्त्यस्य इत्युक्त्वा
एकैकशः सकारस्य लोपः क्रियते। तर्हि किमर्थं सुडागमः किमर्थः इति प्रश्नः भवति। यासुट् सीयुट् इत्यत्र अपि भवति, विशिष्य सुडागमे सकारं कृत्वा पुनः तस्य लोपः किमर्थः इति चेत् वस्तुतः आशीर्लिङ्ग् लकारे सकारस्य श्रवणं भवति। यथा भूयास्ताम्, भूयात् भूयास्ताम् इत्यत्र सकारः, एधिशीष्ट इत्यत्र सकारद्वयमपि भवति। प्रथमः सकारः सीयुटः, द्वितीयः सकारः सुटः। अतः तेषां विधानं व्यर्थं न। यद्यपि विधिलिङ्ग्-लकारं यदा पठामः तत्र प्रयोजनं न ज्ञायते, बिकास् वी जस्ट add and delete, किन्तु प्रयोजनम् अस्ति, अतः सामान्यतः विधीयते। अनन्त्यस्य इत्यस्य कः अर्थः? not at the end। पश्यामः अग्रे। सो सलोपः क्रियते। यास्, अत्र किमासीत् पूर्वं मध्यमपुरुषे? यास् स् इति आसीत्। सो यास् स् अत्र सकारद्वयम् अस्ति, तत्र अनन्त्यस्य सकारस्यैव लोपः भवति। अतः यासुटः यः सकारः तस्य लोपः भवति, अन्ते यः सिपः सकारः तस्य लोपः न भवति। सो अन्यत्र सर्वत्र यासुट् सुट् उभयोः सकारयोः लोपः क्रियते, सर्वेषु प्रत्ययेषु भवति। So you can just remove sakara from everywhere. So if there are two sakaras, you have to apply linga salopo anantyasya twice. Okay. So s. So are there other usages for yasut, siyut, sut without deletion? Yes. As I said, in ashirling lakara, we hear the sakara of both yasut, siyut and sut. All sakaras are heard in ashirling. They are not heard in vidhiling. विधिलिङ्ग् लकारे सकारस्य श्रवणं न भवति, आशीर्लिङ्ग् लकारे भवति। ओके, एवं सर्वत्र सकारस्य लोपे कृते सो अग्रे गच्छामः। अग्रिमस्तरे किं करणीयं? सकारस्य लोपः कर्तव्यः। सो यू आर लेफ्ट विथ, फॉर यासुट् यू आर ऑलवेज लेफ्ट विथ या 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 या, सर्वत्र या इत्येव शिष्यते। सीयुट् इत्यत्र ईय, वस्तुतः ईय इति शिष्यते, तत्र सन्धिकार्याणि भवन्ति। फॉर एग्जाम्पल, when you have या and so यास् मी प्रत्ययः तस्थस्थमिपां तां तं तामः इति अमादेशः कृतः, ततः यासुडागमः यास् आशीर्लिङ्ग् लकारे तदेव स एव प्रत्ययः भूयासम् इत्यत्र भू धातुः यासम् इति प्रत्ययः। यासुट् यासुटः सकारः श्रूयते, किन्तु विधिलिङ्ग् लकारे सः सकारः न श्रूयते। सकारस्य लोपे कृते या तत्र अमिपूर्वः इत्यनेन पूर्वरूपे कृते याम् इति भवति। सो या becomes याम् by अमिपूर्वः। सलोपं कृत्वा तदनन्तरं सन्धिकार्याणि तेषाम् अवकाशः अस्ति चेत् कर्तव्यं भवति। सिमिलर्ली या उहु, यास् उहु, आशीर्लिङ्ग् लकारे भूयासुः इत्येव रूपम्। अत्र तु विधिलिङ्ग् लकारे सकारस्य लोपः। यू हैव या प्लस उहु, तत्र उस्यपदान्तात् इति सूत्रमस्ति। दिस् सूत्र 6196 इस् जस्ट बिफोर अतो गुणे। अतो गुणे इत्यनेन किमुच्यते? अपदान्तात् अकारात् गुणे परतः पररूपं भवति। सो अत्रापि अपदान्तात् अकारात् उसि परतः, when an akara, either rasva or dirgha, at the end of a apadant which is not at padanta, it is followed by us. So apadantad akarat usi paratah pararupam bhavati. अत्रापि पररूपम् इति अनुवर्तते। अतः या उहु आकारस्य उकारस्य च उ इति आदेशे युहु इति भवति। Okay, so ya plus uhu by usya padantat it becomes yuhu. Yat yatam yuhu. Yas sasajushoruhu kharavasanayor visarjaniyah. So yaha yatam yata. Yam, ya plus we get yam.
याव याम इति परस्मैपरप्रत्ययाः। आत्मनेपदे किं भवति? सीयुटः सकारस्य लोपे ईय इति भवति। तत्र ईय इत्यस्मात् वल् वर्णः अस्ति चेत्, सो वल् इस् all vyanjanas other than yakara. Haya varat ityatra vakaradharabhya hal paryantam val. So sutram janimaha lopo vyorvali. Yatra yatra iyta yakarat val varnaha asti chet kimapi vyanjanam. Generally you can take it as a vyanjana. So if the yakara of iy is followed by a vyanjana, we delete it by lopo vyorvali. So iyta becomes ita, ita, iyatam, iran, ithaha, iythaha, lopo vyorvali, ithaha, iyatham, idhvam, iya, ivahi, iyvahi, lopo vyorvali iti lope, ivahi, imahi. Spashtam, evam, you have to follow 4 steps. Sometimes it becomes 5. If you have to do the sandhi, it will be the 5th step. So first step always is the pratyayadesha. There is an adesha for the pratyaya. Second step, add yasut or siyut. Third step, add sut wherever applicable. Sut will not apply to all pratyayas. Yatra takaraha thakaro va asti tatra sut. Chaturtham kim asti. Then this should actually be then salopaha. 4th step is sakarasya lopaha. Lingasya lopo anantyasya ityanena sakarasya lopaha. Salope krite yadi avakashaha asti tarhi sandhihi kriyate. All these are sandhi karyas. They only depend on the varna, not on the anga. So akarat us ityasmin pare pararupam bhavati. Ami pare purvarupam bhavati. Vakara yakarayoho valipare lopaha bhavati. So once we do that, we have the pratyayas yat, yatam, yuhu, yaha, yatam, yata, yam, yava, yama. Ita, iyatam, iran, ithaha, iyatham, idhvam, iya, ivahi, imahi. Avagatam? Any questions so far? Ete pratyayaha anadantasya angasya abhyastasya angasya samanam. They are common to all of them. There is no difference. Okay. Why no iyadesha using atongitaha? We are coming to that. So if the anga is adanta, good question. So next, what happens if the anga is adanta? Okay, before that, this is not atongitaha. Where is atongitaha? Here, in iyatam. So atra atongitaha iti na bhavati, tatah purvam atoyeyaha iti bhavati. Here, atongitaha, you have iy atam. The akara is not following the adanta anga. Okay. Yatra akaraha adanta angat paraha bhavati, tatra atongitaha ityanena iyadeshaha bhavati. Atra siyudagame krite akaraha adanta angat paraha nasti. Ataha atongitaha iti na bhavati. Kintu tat samanam tatah purvatanam sutram asti. Ato yeyaha iti. Very, very similar. Iy adeshaha. Ya iyaha. Ya ityasya iy iti adeshaha bhavati. Kada ataha adantadangat parasya sarvadhatuka avayavasya. Punaha etadapi vidhilinglakare eva. Sarvadhatukam asti. Ashirlinglakare na bhavati. So tatra bhuyat ityeva bhavati. Angamapi tatra adantam nasti iti bhinnam. Asti chedapi tatra na bhavati. Sarvadhatuka avayavasya ya ityasya iy adeshaha bhavati. So bhava yat. So bhava iti adantam angam. Ato yeyaha ityanena ya ityasya iy adeshaha. Bhava iy t. Atra punaha lopo vyorvali iti akarasya lope bhava it bhavet iti rupam bhavati. So sarvatra ya uhu tatrapi ya ityasya iy adeshaha.
before you do the pararupa, you will have to do the adesha because it is an angakarya. So bhava iy uhu gune krite bhaveyuhu. So sarvatra bhavati, yatra parasmaipadeshu sarvatra ya iti asti, ataha angam adantam asti chet sarvatrapi ya ityasya iy adeshah यकारस्य लोपः इत इताम इयुः अत्र वल् नास्ति इय उस् इयुः इहि इस् इयस् तत्रापि वल् अस्ति अतः लोपः भवति इहि इतम् इत इयम् उहु अम् उभयत्र यकारस्य लोपः न भवति तत्र वल् नास्ति इत्यतः अन्यत्र सर्वत्रापि यकारस्य लोपे इत् इताम् इयुः इहि इतम् इत इयम् इव इम इति प्रत्ययाः आत्मनेपदे समानं कोऽपि भेदः नास्ति ईत ईयातामीरन् ईथाः ईयाथामीध्वम् ईय ईवहि ईमहि इति प्रत्ययाः Any questions? Is this clear? So अंगम अनदन्तम अभ्यस्तं वा अस्ति चेत् यात् यातां युः याः यातं यात याम याव याम इति प्रत्ययाः अंगम अदन्तम् अस्ति चेत् इत् इताम् इयुः इहि इतम् इत इयम् इव इम इति प्रत्ययाः आत्मनेपदे उभय सर्वेषां धातूनां ईत ईयातामीरन् ईथाः ईयाथामीध्वम् ईय ईवहि ईमहि इति प्रत्ययाः केऽपि प्रश्नाः सन्ति वा? Okay, now I'll ask a question. When we see these pratyayas, ete pratyayah drishyante, पूर्वं यत्र लट्लकारे वा लङ्लकारे वा लोट्लकारे वा ये प्रत्ययाः दृष्टाः सेतीतः अन्ति स्थितः थामि वहमः इत्यादि तेषाम् एतेषां प्रत्ययानां च कः भेदः? What is the one thing that strikes when we look at these pratyayas and when we look at those pratyayas? Just think. They all seem to have ikara and ikara finally. Right. So we have done a uniformatized all pratyayas. All of them start with the same letter. Okay. So when we were thinking of ajadi, haladi, such difference is completely erased because all pratyayas are ajadi. That is one. There is one more key difference. So sarve pratyayaha ajadi pratyayaha iti prathamam samyak. Dvitiyam kim? There is one more very important difference, especially when we think from the point of view of prakriya. We will only have to apply the sandhi finally. Sandhi, yes. Why will not we do other karya? What is the other distinction? What was the other difference we used to see in the other cases? Say, to think whether the pratyaya is what? Pit or apit, Bhagini? Exactly. The pit or apit distinction is also erased here. Why? Yasut is ngit. So everywhere you do yasut, immediately all parasmaipada pratyayas are ngit. There is no pit apit here. In atmanepada, anyway, all pratyayas are sarvadhatukam apit. Everything is apit. So the entire set is apit. No distinction between pit and apit. Sarvam api apit. That is ngit. And sarvam api ajadi. Okay. So the prakriya, actual prakriya, so there it was different things. We had to think pit pratyayah chet kim bhavati, apit chet kim bhavati, tatra punaha haladi chet kim bhavati, ajadi chet kim bhavati. All that is gone. You just need to know one form. Prathamam rupam janimah chet sarvam nyayate. Tavadeva. There is only one thing we need to know. So the angakarya for vidhiling is very, very easy. Pratyaya nirmanam कठिनं न किन्तु तत्र चत्वारि अथवा पञ्च सोपानानि भवन्ति किन्तु अङ्गकार्यम् अत्यन्तं सरलं भवति सो प्रकृति प्रत्यय योजनम् अङ्गम् अदन्तम् अस्ति चेत् so first we will take this is even easier because उभयत्रापि इकारः वा ईकारः वा अङ्गम् अदन्तम् अस्ति सर्वत्रापि आद्गुणः अन्यत् किमपि नास्ति so भव इत् भवेत् भवेतां भवेयुः
भवेः भवेतं भवेत भवेयं भवेव भवेम सर्वत्रापि आद्गुणः एवम् आत्मनेपदे अपि एध ईत एधेत एधेयाताम् एधेरन् एधेथाः एधेयाथाम् एधेध्वम् एधेय एधेवहि एधेमहि किमपि नास्ति। सो तत्र दशमगणस्य यदा कुर्मः चोरयेत् चोरयेताम् चोरयेयुः यकारद्वयमस्ति चोरयेः चोरयेतं चोरयेत चोरयेयम् चोरयेव चोरयेम चोरयेत चोरयेयाताम् यत्र यत्र यकारद्वयमस्ति विशिष्य लेखने we have a tendency to skip one of the yakaras. So for example, this one very common. I myself have done this mistake. All my students do the mistake. Chorayetam. We write this as chorayetam, forgetting the ya in between. So choraye yatam, chorayeran, chorayethaha, choraye yatham, chorayedhvam, chorayeya. Neither choraya nor choraye. So chorayeya, chorayevahi, chorayemahi. So you have to make sure you are writing everything when you are doing the sandhi. Sarvatra adgunaha iti gunaha. Adantam angam asti chet. So 1, 4, 6, 10 sarvatra samanam. Anadantam abhyastam asti chet. Tatrapi vastutaha bahu saralam eva. Ekaikashah pashyamah. Sarvamapi atraiva asti. Anyesham gananam dhatavah atraiva santi. So adau ad dhatuhu. So ad yat kevalam parasmaipadi dhatuhu. So ad yat adyat sandhihi api nasti. So you just do adyat adyatam adyuhu adyaha adyatam adyata adyam adyava adyama kimapi nasti. You just join the letters and keep. Very similar with han. Hanyat hanyatam hanyuhu hanyaha hanyatam hanyata hanyam hanyava hanyama. अत्रापि किमपि न भवति. नश्चापदान्तस्य झलि न भवति. कुतो न भवति? झल न. गमः न जन खन घसाम लोपः न भवति because it is for ajadi. Okay. And again the other one, what is it? Anudattopadesha vanati tanotyadinam झलि किङ् इति. तत्रापि झल् वर्णः एव अपेक्ष्यते. अतः न लोपोऽपि न भवति उपधा लोपोऽपि न भवति. Just join hanyat hanyatam hanyuhu hanyaha hanyatam hanyata hanyam hanyava hanyama. Juhu atrapi kimapi nasti. Juhuyat juhuyatam juhuyuhu juhuyaha juhuyatam juhuyata juhuyam juhuyava juhuyama. Bhi dhatohu. Sorry, there is a typo. The anga is bibhi ikarantam. Atra bhiyo anyatarasyam iti vikalpena hrasvaha bhavati. So we can have bibhiyat bibhiyatam bibhiyuhu bibhiyaha bibhiyatam bibhiyata bibhiyam bibhiyava bibhiyama. When we apply bhiyo anyatarasyam hrasvaha ikaraha bhavati. Athava bibhiyat bibhiyatam bibhiyuhu bibhiyaha bibhiyatam bibhiyata bibhiyam bibhiyava bibhiyama dirghaha. Tatra sutram kimapi napekshyate. केवलम अंगस्य प्रत्ययस्य योजनम्. ज्ञाताः विषयाः इति किञ्चित् शीघ्रम् उच्यते. कुत्रापि पुनः वक्तव्यं चेत् कृपया पृच्छन्तु. सो सुनु किमपि नास्ति. सुनु यात् सुनुयात् सुनुयात् सुनुयातां सुनुयुः सुनुयाः सुनुयातं सुनुयात सुनुयां सुनुयाव सुनुयाम. आत्मनेपदे सुनु ईत हुष्णुवोः सार्वधातुके इति यण् भवति. श्नु प्रत्ययान्तस्य अजादौ सार्वधातुके यण्. सो सुन्वीत सुन्वीयातां सुन्वीरन् सुन्वीथाः सुन्वीयाथां सुन्वीध्वं सुन्वीय सुन्वीवहि सुन्वीमहि. सिनु धातोः समानम्. सिनुयात् सिन्वीत हुष्णुवो सार्वधातुके इति यण्. सप्तमगणे रुनध यात् और रुनध ईत. यथा मया उक्तम् उभयोः पदयोः ङित्वं विहितमस्ति. So yasut is ङित्. In atmanepada because of sarvadhatukam apit we have ङिद्वद् bhava.
Therefore, sarvatrapi shnasor ityanena allopah bhavati. So, runadh ityatra runadh. Atrapi runadh. Tasya nashtapadantasya jali anuswarasya parasavarnah. So, rundh. In all cases, the anga will become rundh. Rundhyat, rundhyatam, rundhyuh. Rundhyaha, rundhyatam, rundhyata. Rundhyam, rundhyava, rundhyama. Rundhita, rundhiyatam, rundhiran. Rundhithaha, rundhiyatham, rundhidhvam. Rundhiya, rundhivahi, rundhimahi. Anyat kimapi na bhavati. Anything else we studied. No scope for any of it. Jashastathordhodhaha or Jarojari Savarne Kharicha. None of them applies because there is no nimitta for any of them. Okay, you can go and think. See, that is another interesting exercise. You can go back and see what were the usual sutras you were applying for Rudha Dhatu. Why is it not applying here? What is the nimitta that is missing? Say, why don't I apply Jashastathor Dhodhaha? Because there is no takara or thakara following the Jash. Why don't I apply Jarojari Savarne? Tatha Chintanena Sutrasya Jnanam Sthirataram Tishtati. It is then that we become aware of all the nimittas that are required for a sutra to operate. Samanam bhinad ityatra shnasorallopaha iti allope bhind. Bhindyat bhindyatam bhindyuh. Bhindyaha bhindyatam bhindyata. Bhindyam bhindyava bhindyama. Bhindita bhindiyatam bhindiran. Bhindithaha bhindiyatham bhindidhvam. Bhindiya bhindivahi bhindimahi. Ashtamagane parasmaipade kimapi na bhavati. Tanuyat tanuyatam tanuyuh. Atmane pade tanu ita. Ikoyanachi ityanena yanadeshe. Tanvita. Tanvita tanviyatam tanviran. Samanam sanuyat sanuyatam sanuyuh. Sanvita sanviyatam sanviran. Antimaha क्रीणायात्. So अत्र भेदः अस्ति. परस्मैपदे आत्मनेपदे भेदः. यतोहि परस्मैपदे हलादि प्रत्ययः अस्ति. ईहल्यघोः इत्यनेन ईकारः भवति. क्रीणीयात् क्रीणीयातां क्रीणीयुः. क्रीणीयाः क्रीणीयातं क्रीणीयात. क्रीणीयां क्रीणीयाव क्रीणीयाम. आत्मनेपदे श्नाभ्यस्तयोरातः इत्यनेन आकारस्य लोपः भवति. क्रीणीत क्रीणीयातां क्रीणीरन्. सो श्रवणे समानं श्रूयते. यतोहि उभयत्र ईकारः एव श्रूयते. किन्तु आत्मनेपदे सः सीयुटः ईकारः. परस्मैपदे ईहल्यघोः इति आकारस्य ईकारादेशः विहितः. अतः उभयत्रापि ईकारश्रवणे अपि प्रक्रिया भिन्ना. परस्मैपदे सर्वत्र ईहल्यघोः इति आकारस्य ईकारादेशः क्रियते. आत्मनेपदे श्नाभ्यस्तयोरातः इति आकारस्य लोपः क्रियते. समानं प्रीणीयात् प्रीणीयातां प्रीणीयुः. प्रीणीयाः प्रीणीयातं प्रीणीयात. प्रीणीयां प्रीणीयाव प्रीणीयाम. प्रीणीत प्रीणीयातां. सो अत्र अङ्गं प्रीण आकारस्य लोपे. सो प्रीण ईत. प्रीणीत प्रीणीयातां प्रीणीरन्. प्रीणीथाः प्रीणीयाथां प्रीणीध्वं. प्रीणीय प्रीणीवहि प्रीणीमहि. केऽपि प्रश्नाः? एतेषां रूपाणां सिद्धिः कर्तव्या इति गृहकार्यम्. सो अनेन अस्माभिः सर्वे सार्वधातुकलकाराः अधीताः. लट् लङ् लोट् विधिलिङ्. अग्रिमवर्गादारभ्य आर्धधातुकलकाराः अधीयन्ते. सो तत्र सार्वधातुकप्रपञ्चः भिन्नः, अर्धधातुकप्रपञ्चः भिन्नः. So you will have to forget many of the things that we are used to in Sarvadhatuka. Okay, like first thing, Gana Bhedaha. So Prathama, Dvitiya, Tritiya, Ganaha iti Ganabhedaha napekshate ardhadhatuke. Sarveshu Ganeshu Samanam Bhavati. Gana Vikaranaha na bhavanti ardhadhatukalakareshu. So all the stuff with Kartari Shap Divadibhyashyan, we no longer need it. So tat kimapi napekshate yatohi tatra lakara vikaranaha eva bhavanti ardhadhatukeshu gana vikaranaha na bhavanti. So again the pit and apit distinction also
we will not need mostly. Kadachit apekshate, but most of it we don't need, because the vikarana which comes in between, like in Vidhiling, the moment you have a lakara vikarana coming in, like say for example, rit lakare sarvebhyah dhatubhyah vihitasya rit lakarasya sya iti bhavati. Okay, that sya is an ardhadhatuka pratyaya. So there is no pit, apit or sarvadhatukam apit. Sarvadhatukam apit is purely for sarvadhatukas. Ataha saha bhedaha tatra napekshite. So all these we can leave behind with sarvadhatukas. And there is one major thing to be learnt in ardhadhatukas is it. Okay. So etavat paryantam itaha idagamasya vishaye kimapi na चिन्तितम् यतोहि अत्र इडागमस्य प्रसक्तिः एव नास्ति सार्वधातुकलकारेषु, किन्तु यदा आर्धधातुकम् इत्युच्यते झटिति तत्र इडागमः एव अत्यन्तं प्रधानः भवति. So the moment you think of ardhadhatuka, whether it is in tinganta or kridanta, so the first and the key thing is it. Do we get it? Do we not get it? तद् ज्ञायते चेत् प्रक्रियायाः अर्धभागः ज्ञातः एव. अतः आदौ इडागमस्य विषये किञ्चित् विचारं कृत्वा अनन्तरम् आर्धधातुकलकारेषु का प्रक्रिया. वस्तुतः आर्धधातुकलकाराः सरलाः. 4 of them, there are 6. 4 of them are very easy. लुट्, लृट्, एवं आशीर्लिङ्, लृङ्. So तत्र सारल्यमेव. The only 2 challenging lakaras are lit and lung. Okay. So the challenge is because of the reverse what we saw today. Say whenever we make the pratyaya uniform, either by adding an agama or by adding a gana, lakara vikarana, yatra, wherever the pratyaya is uniform, the prakriya will be uniform. Okay. So where there is no vikarana, like in lit lakara, tatra vikaranaha eva nasti. Evam lung lakaraha, tatra vikaranaha asti, kintu vikaranasya bhavaha prabhedaha santi. So there is sich, there is ang, there is chin, and so on. So because of that, there is a wide variety in those. Ante pashyamah, chinta nasti. Tatah purvam chatvaraha lakaraha saralaha eva. Okay. So atra समापयामः. Yes, you have a question? Can you upload the 9th class 9 video? Some classes are missing. Yeah, I will do that. I think they were deleted because of a space issue. I'll upload them. Just drop a message on which is missing, or I'll find out and I'll add them. Yeah, sure. Thanks. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते.